नमस्ते रुद्ररूपेभ्यः मूषिकवाहन मोदकहस्ते चामरकर्णविलम्बितशोभे वामनरूपमहेश्वरपुत्रे विघ्नविनायक पादनमस्ते कन्यमूलमहागणपति भगवाने ओम लोकवीरं महापूज्यं सर्वरक्षाकरं विभुं पार्वती हृदयानन्दं साष्टांगं प्रणमाम्यहं विप्रपूज्यं विश्ववन्दं विष्णुशम्भो प्रियं सुदं शिवप्रसादनिरतं साष्टांगं प्रणमाम्यहं भक्तमातानगमनं कारुण्यामृतपूरितं सर्वविघ्नहरं देवं साष्टांगं प्रणमाम्यहं अस्मत्कुलेश्वरं देवं अस्मशत्रुविनाशनं अस्मदिष्टप्रदातारं साष्टांगं प्रणमाम्यहं पाण्डेशवंशतिलकं केरलेकेलिकम् आकर्तानवं देवं साष्टांगं प्रणमाम्यहं पञ्चरत्नैक्यमेतस्य नित्यं सोढं पठेतरः तस्य प्रसन्नो भगवान् शास्त्रावसति मानसे अरुणोदय सङ्काशं नीलकुण्डलधारिणं नीलाम्बरधरं देवं वन्देऽहं ब्रह्मनन्दनं रामबाणं वामहस्ते लोकनेत्रं च दक्षिणे विलसत्कुण्डलधरं देवं वन्देऽहं विष्णुनन्दनं लङ्कारूपं रक्तनेत्रं सर्वमालाविभूषणं वीरवज्रधरं क्रोधं वन्देऽहं शम्भुनन्दनं पिण्डोद्घाटकोपेतं पूर्णचन्द्रनिवारणं विराटरूपसहस्रारं वन्देऽहं पाण्डनन्दनं भूतवेतालसंसेव्यं काञ्चनाद्रिनिवासिनं मणिकण्ठाभिधिख्यातं वन्देऽहं शक्तिनन्दनं पितारुद्रोऽभिषक्तुना संसारकारं महं वन्दे महावैद्यं दयानिधिं ओम श्री भूतनाथ सदानंद सर्वभूतदयापरा रक्ष रक्ष महाभागो शास्त्रे तुभ्यं नमो नमः ओम श्री भूतनाथ सदानंद सर्वभूतदयापरा रक्ष रक्ष महाभागो शास्त्रे तुभ्यं नमो नमः ओम श्री भूतनाथ सदानंद सर्वभूतदयापरा रक्ष रक्ष महाभागो शास्त्रे तुभ्यं नमो नमः शबरी पर्वते पूज्यं शान्तमानससंस्थितं भक्तशुभाकाङ्कारं अय्यप्पं प्रणमाम्यहं జ్ఞానంతో అజ్ఞానంతో తెలిసి తెలియక మేము చేసిన సకల ఒప్పులను మన్నించి కాపాడినట్టు ఓ శ్రీ హరిహరసిన ఆనందమిత్రం అయ్యన్ అయ్యప్ప ఈ పాదారవిందములు నాకు శరణం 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 స్వామియే శంకరాయ శంకరాయ सुब्रह्मण्य स्वामी स्वामी
कामान् पशवान् भवति यामेवं वेद यो कामायतनं वेद आयतनवान् भवति राजाधिराजाय प्रसय्य साकिने नमामि वै श्रवणाय वर्महे क्षमे कामाय महिमा आवेश्वरो वै श्रवणो ददातु कुबेराय वै श्रवणाय महाराजाय नमः ॐ तद्ब्रह्मा ॐ तद्वायुः ॐ तदात्मा ॐ तत्सत्यम् ॐ तत्सर्वम् ॐ तत्पुरोर्नमः अन्तश्चरतिरूपेषु गुहायां कृष्णमूर्तिषु तं वैज्ञस्तमषट्कारस्तगमिन्द्रस्तगो रुद्रस्तम् विष्णस्तं ब्रह्मत्वं प्रजापतिः वन्दनापनाभो ज्योतिरसोभृतं ब्रह्मभोद्भवस्तवरम् ईशानस्तर्वविद्यानाम् ईश्वरः सर्वभूतानां ब्रह्मादिपदं ब्रह्मणोदिपदं शिवो मे अस्तु सदा शिवो भूतनाथाय विद्महे भवपुत्राय धीमहि तन्नो श्रीपादशास्त्र प्रचोदयात् तव पादारविन्दयोः वेदोक्तस्वरमन्त्रमश्नुसर्वयामि तव पादारविन्दयोः आत्मप्रदक्षिणपूर्वकनमस्कारं समर्पयामि तव पादारविन्दयोः साष्टाङ्गनमस्कारं समर्पयामि तव पादारविन्दयोः छत्रचामरादिसमस्यक्षोपचार भक्तोपचार मंत्रोपचार समयोपचार शास्त्रोपचार तंत्रोपचार